ब्राह्मे श्वेतवराह कृपे वैवस्वर्मन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे आदिवराहक्षेत्रे स्वभूतान्यावः प्राणावः पशवः आवो नमावो दमावः सम्राडावो विराडावः मसनिधेमनरस्मासु चक्षुः पुनः प्राणभ्यनो अधेहि भोगमिमं वैच्छामि देवाय परमात्मने राहिमान्नर्कघोरा दिव्यज्योतिर्नमोऽस्तुते श्रीमहाभगवते रुद्राय सिंहोऽं पश्चिमांगरुद्राय नमः वाहनम् वृषभो यस्य सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः रुद्राय नमः तत्पुरुषाय विद्महे महादेवाय भोमुखाय रत्नधारायोऽधिकारिषदस्य आद्येन स्नपयाप्नोति आचार्याय दक्षिणादशगावस्वत्साः स्वर्णरत्नमणिभूषिता वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च प्रख्यदते च नमो वक्रिकेभ्यो देवानागो हृदयेभ्यो नमो वृक्षेणगे अर्हन् विहर्षिमानस्तोके आतेपितं मरुतागो सुम्रमेदो मानः सूर्यश्च नमः वो नमः नमः तन्वानेभ्यो नमः प्रणिधानेभ्यश्च नमः वो नमः नमः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।